പുരാതന സംസ്കൃത കവിഷു അഗ്രഗണ്യഃ ഏവ മഹാകവി കാളിദാസഃ സംസ്കൃത സാഹിത്യേ തേന വിരചിതാനി കാവ്യാനി അമൂല്യ രത്നാനി ഇവ ശോഭതേ ഭാരതീയ ഷേക്സ്പിയർ ഇതി നാമ്നാ സഹ വിശ്വവിഖ്യാതഃ രാജാ വിക്രമാദിത്യസ്യ രാജസഭായാം നവരത്നേഷു പ്രമുഖഃ ഏവ സഹ കുമാരസംഭവ രഘുവംശ മേഘദൂത अभिज्ञान शाकुंतलादि काव्येषु कवेहे वर्णना चातुर्यं उपमा लालित्यं च परिलसति संदेश काव्येषु कालिदासस्य मेघदूतं अध्यापि जनानां मनसि तरंगं जनयन्ति अधुना उज्जयिनी प्रदेशे वर्तमान कालिदास स्मारकस्य अनुस्मरणं कृत्वा मेघदूत काव्यस्य कतिपय श्लोकानां आस्वादनं कुर्मः कश्चित् काङ्गा विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तं गमित महिमा वर्षभोग्येन भर्तु यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगीत्याश्रमेषु तस्मिन्नत्रौ कदिचिदबला विप्रयुक्तः स कामी नीत्वा मासान् कनकवलयप्रंशरिक्तप्रकोष्ठ आषाढस्य प्रथमदिवसे मेघमाश्लिष्टसानुम् प्रक्रीडा परिणत गज प्रेक्षणीयं ददर्श तस्य स्थित्वा कथमपि पुरः कौतुकाधानहेतोरन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यो मेघालोके भवति सुखिनोऽप्यन्यथा वृत्तिचेतः कंठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे प्रत्यासन्ने नफसि दयिता जीविदालम्बनार्थी जीमूतेन स्वकुशलमयीं हारयिष्यन् प्रवृत्तिं सः प्रत्यग्रैकुटजकुसुमैकल्पिदार्घाय तस्मै प्रीत प्रीति प्रमुख वचनम स्वागतम व्याजहार अद्य वयम् एकां लघुकथां श्रुणुमः एकस्मिन् ग्रामे एकः गुरुः अस्ति गुरोः शिष्यद्वयमपि अस्ति एकदा सः गुरुः एकां तीर्थयात्रां गन्तुम् उद्युक्तः अस्ति तस्मिन् समये सः गुरुः शिष्यद्वयं समीपम् आहूय एवम् अवदत् अहं तीर्थयात्रां गच्छामि मम आगमनपर्यन्तं भवन्तः अस्य धान्यस्य संरक्षणं कुर्वन्तु इति वदति एकः शिष्यः गुरुणा दत्तं धान्यं सुवर्णपेटिकायां स्थापितवान् प्रतिदिनं धान्यस्य पूजामपि कृतवान् किन्तु द्वितीयः शिष्यः एतत् धान्यं समीपे विद्यमान कृषिक्षेत्रे वपनं कृतवान् अनन्तरं प्रतिदिनं जलसेचनं सस्यसंरक्षणम् इत्यादि कृतवान् कतिपयमासानन्तरं गुरुः तीर्थयात्रां समाप्य प्रत्यागतवान् तदा सः शिष्यान् पृष्टवान् अहं गमनसमये भवतां समीपं स्वल्पं धान्यं दत्तवान् तत् प्रत्यर्पयतु तथा प्रथमः शिष्यः तस्य पेटिकातः निक्षिप्तं धान्यम् आदाय गुरुं समर्पितवान् किन्तु धान्यं चूर्णरूपेण नाशितवान् गुरुः मौनं पालयति द्वितीयः शिष्यः प्रतिपृष्टवान् धान्यं कुत्र अस्ति शिष्यः अवदत् भवान् मया सह आगच्छतु तदनन्तरं ते कृषिक्षेत्रं गतवान् सस्य पूर्णं क्षेत्रं दृष्ट्वा गुरुः आश्चर्यचकितः भवतः गमनसमये
संस्कृतम्।